धारावाहिकं गीताप्रश्नोत्तरं द्वितीयोऽध्यायः। लेखकः श्रीनारदोपाध्यायः। धृतराष्ट्र उवाच। तदा रथमध्ये उपविशतः अर्जुनस्य स्थितिः कीदृशी जाता सञ्जय? सञ्जय उवाच। महाराज, अतीव उत्साहेन योद्धुम् आगतः अर्जुनः इदानीं कार्पण्यदोषेण नितरां खिन्नतां गतोऽस्ति। तस्य नेत्रे अपि अश्रुपूर्णे आकुले च दृश्येते, अर्थात् दर्शनाक्षमे अपि न स्तः। एतादृशं विषादग्रस्तम् अर्जुनं दृष्ट्वा कृष्णः इदं वाक्यम् अब्रवीत्। तत् किं वाक्यं स्यात् कृष्णस्य? कामं श्रावय तावत् सञ्जय। श्रीकृष्ण उवाच। हे पार्थ, एतादृशे विषमावसरे एतत् कातर्यं त्वयि कुतः समागतम्? यच्च अनार्यैः जुष्टं न वा स्वर्गप्राप्तिकरं न च कीर्तिकरं हि स्यात्। अतः अर्जुन, त्वम् एतादृशीं नपुंसकतां मा गच्छ, एषा त्वयि न सङ्गच्छते। हे अरिमर्दन, एतादृशं तुच्छं हृदय दौर्बल्यं परित्यज्य युद्धाय उत्तिष्ठ। कृष्णस्य एतद् वचनं श्रुत्वा अर्जुनः किम् अब्रवीत् सञ्जय? अर्जुन उवाच। हे मधुसूदन, मरणात् नाहं बिभेमि, परन्तु एतेषां मरणात् हि बिभेमि करुणावशतः। भीष्मद्रोणौ एतौ द्वावपि गुरु पूजार्हौ च स्तः। एतौ प्रति तु कटाक्षदृष्टिः अपि अनुचिता। पुनः एताभ्यां सह शस्त्रैः कथं योद्धुं शक्नुयामहम्? नोचितम् एतत् सर्वथा। अर्जुन, तर्हि कर्तव्यपालनविषये अन्यदपि चिन्तनीयं स्यात् वा तव? हे कृष्ण, एतान् आदरणीयान् गुरुजनान् हन्तुं नाहं कदापि शक्नुयाम्। तादृशं घोरकार्यं विहाय अस्मिन् मनुष्यलोके तु भिक्षाटनं हि वरं कल्याणकारं च भवेत् मत्कृते। यदि एतैः सह युद्धं कुर्यां, तथापि तु गुरुजनानां रुधिरेण रञ्जितान् अर्थकामयुतान् भोगान् हि तु भुञ्जीयनु। अनेन कथं वाहं शान्तिम् अनुभवेयम्? एवं चेत् त्वं पुनः किं कर्तुम् औचित्यं मन्यसे? हे भगवन्, वयम् एतदपि न जानीमः यत् युद्धम् उचितम् उताहो अनुचितम्। युद्धे वयं जयेम उत ते जयेयुः इत्यपि न जानीमः। यान् हत्वा वयं जीवितुमपि नेच्छामः इति तु विशेषवार्ता। परन्तु एते हि धृतराष्ट्रपक्षीयाः अस्माकं सम्मुखे स्थिताः योद्धुकामाः च अवलोक्यन्ते। एतान् कथं हन्यामः वयम्? अहो! यदा स्वयं निर्णेतुम् असमर्थः असि, तदा त्वं कम् उपायं चिन्तितवान् अर्जुन? भगवन्, कार्पण्यदोषैः उपहतस्वभावयुक्तस्य मम बुद्धिः धर्मनिर्णयविषये अवकुण्ठिता अस्ति। अतः त्वामेव पृच्छामि यत् मत्कल्याणं केन उपायेन भविष्यति इति सुनिश्चितम् एकं वचनं वद। तवाहं शिष्योऽस्मि, तव चरणकमले प्रपन्नं मां शिक्षय। परन्तु पूर्वं त्वया यत् युद्धविषये कथितं पुनस्तत् मा कथय इति निवेदयामि। यतो हि धनधान्यसम्पन्नं निष्कटकं राज्यं देवानाम् आधिपत्यं च प्राप्नुयां चेदपि इन्द्रियाणां शोकः निवृत्ततां गच्छेत् इति न पश्यामि कदापि। अर्जुनस्य शोकयुक्तवचनस्य अनन्तरं पुनः किम् अभूत् सञ्जय? राजन्, अहं युद्धं न करिष्ये इति निद्राविजयी अर्जुनः अन्तर्यामिणं भगवन्तं श्रीकृष्णं स्पष्टम् उक्त्वा तूष्णीम् अतिष्ठत्। अर्जुनः यदा निर्वचनः जातः
तदा श्रीकृष्णः तं किम् अकथयत् सञ्जय? सेनयोर्मध्ये परमविषादेन व्याकुलम् अर्जुनम् अन्तर्यामी भगवान् श्रीकृष्णः प्रहसन् इव एवम् अकथयन्। किम् अकथयत्? अर्जुन, त्वं पण्डितवत् महत् कथनं भाषसे, परन्तु त्वया अशोच्याः शुच्यन्ते। पश्य अर्जुन, पण्डिताः चेत् गतप्राणान् अगतप्राणान् च प्रति न कदापि शोचन्ते। भगवन्, ते कथं न शोचन्ति वा? पश्य, अहं त्वम् इमे राजानः च पूर्वं न स्म इति न, अग्रे अपि न भविष्यामः इत्यपि न। अर्थात् वयं पूर्वमपि आस्म, अग्रे अपि भविष्यामः एव इति सम्यक् अभिज्ञाय पण्डिताः न कदापि शोचन्ते। एतत् कथम् अभिज्ञायते भगवन्? हे पार्थ, देहधारिणः देहेऽस्मिन् यथा कौमारं, यौवनं, जरा इत्यादयः अवस्थाः भवन्ति, तथैव अयं देहधारी प्राणी अन्यानि शरीराणि अपि प्राप्नोति। अतः एतस्मिन् विषये पण्डिताः न विमुह्यन्ति। देहे नानावस्थाः आयान्ति इति तु स्वाभाविकमेव, उचितमपि। परन्तु यदा अनुकूलप्रतिकूलादिपरिस्थितयः समायान्ति तदा अस्माभिः किं कर्तव्यं भगवन्? हे कुन्तिपुत्र अर्जुन, इन्द्रियाणां भोगविषयाः ये सन्ति ते सर्वे अपि अनुकूलस्थितौ सुखदायिनः, एवमेव प्रतिकूलस्थितौ च दुःखदायिनः भवन्ति। एते गताः अगताः अनित्याश्च सन्ति। अतः त्वम् एतान् सहस्व, तान् आश्रित्य एवं विकारवान् मा भव। अनया तितिक्षया तेषु विषयेषु निर्विकारत्वेन च कः लाभः? हे पुरुषश्रेष्ठ अर्जुन, एते अनित्याः इन्द्रियविषयाः सुखदुःखादिषु समं तिष्ठन्तं पुरुषं न कदापि व्यथयन्ति। अतः तादृशः पुरुषः कुतः सिद्धाम् अमरताम् अनुभवितुं समर्थः भवति। सः पुरुषः कथं तत् अमरत्वम् अनुभवति? सतः अर्थात् चेतनतत्त्वस्य सत्तायाः न कदापि अभावः भवति। एवञ्च असतः अर्थात् नाशवतां वस्तुपदार्थादीनां सत्ता एव नास्ति। तत्त्वदर्शिभिः अनयोः सदसतोः तत्त्वं प्रत्यक्षं दृष्टमस्ति, तस्मात् हि ते अमरताम् अनुभवन्ति। तत् सत् तत्त्वम् इत्युक्ते किं भगवन्? येन इदं सर्वं जगत् व्याप्तं वर्तते तत् त्वम् अविनाशि विद्धि। तस्य अविनाशिनः विनाशं न कश्चिदपि कर्तुमर्हति। पुनः असत् चेत् किं भगवन्? हे अर्जुन, अस्य अप्रमेयस्य अविनाशिनः नित्यस्य वा देहिनः समस्ताः इमे देहाः आद्यन्तवन्तः विनाशिनः च सन्ति। अतः हे वीर अर्जुन, त्वं युद्धरूपं कर्तव्यम् अवश्यं कुरु। अस्मिन् युद्धे मरणं तु सहे अहं, परं मद्द्वारा मारणं न कदापि सहे। नैव अर्जुन, यः अविनाशिनं शरीरिणम् अर्थात् आत्मानं शरीरवत् मरणशीलं मन्यते, एवं यश्च शरीरिणं मारयितारं मन्यते, तौ उभावपि न किमपि जानीतः। यतोहि अयं शरीरी आत्मा न कमपि हन्ति, न वा केनापि अयं हन्यते। अयं शरीरी कथं वा मरणशीलं नैव भगवन्? अस्य शरीरिणः जन्म न कदापि जायते, न वा अस्य कदाचित् मृत्युः हि भवति। अयं सकृत् भूत्वा पुनः भविता इत्यपि न, अयं तु जन्ममरणरहितः सदैव विद्यमानः
शाश्वतः एवञ्च अनादिः वर्तते। अन्यत् किं शरीरे हन्यमाने सत्यपि अयं न हन्यते कदापि। अनेन ज्ञानेन किं स्यात्? हे भ्रातः, यः मनुष्यः एनं शरीरिणम् अविनाशिनं नित्यं जन्ममृत्युरहितम् अव्ययं च जानाति, सः कथं वा कं नु हन्ति घातयति वा? तर्हि कः म्रियते प्रभो? शरीरं हि म्रियते इति सदृढं विद्धि। यथा जीर्णवस्त्रं परित्यज्य मनुष्यः नववस्त्रं परिधारयति, तथैव अयं शरीरी जीर्णं शरीरं परित्यज्य अन्यत् नवशरीरं प्रति गच्छति। नवशरीरं प्राप्य अस्मिन् शरीरिणि कोऽपि विकारः आगच्छेत् किं भगवन्? अस्मिन् कोऽपि विकारः कदापि नायाति, यतोहि एनं शरीरिणं शस्त्राणि छेत्तुं न शक्नुयुः, एनम् अग्निरपि न दहति, एनं जलमपि न क्लेदयति, न वा वायुः एनं शोषयति। अस्य छेदनादिकं कथं न सम्भवति? अर्जुन, अयं शरीरी स्वयम् अछेद्यः, अदाह्यः, अक्लेद्यः, अशोच्यः च वर्तते। अयं नित्यः, व्यापकः, निश्चलः, सनातनः च वर्तते। अयं न इन्द्रियाणां विषयोऽपि, न वा अन्तःकरणस्य हि विषयोऽयं, न वा कदाचित् अस्मिन् कोऽपि विकारः हि जायते। तस्मात् एनं शरीरिणम् एवं ज्ञात्वा त्वं शोचितुं नार्हसि अर्जुन। शरीरी विषयः अशोचनीयः इति तु सत्यमेव, परन्तु शरीरविषये तु शोकः आयाति एव नु, अतः किं वा करवाणि? न हि अर्जुन, शरीरविषये अपि शोकः करणीयः नास्ति, यतोहि सर्वे प्राणिनः जन्मतः पूर्वम् अव्यक्ताः आसन्, मरणानन्तरम् अपि अप्रकटाः हि भविष्यन्ति। केवलं मध्ये इमे देहाः प्रकटाः दृश्यन्ते। अस्मिन् विषये कस्य कः विलापः, का वा परिदेवना? आं भगवन्, प्राणिनः मध्ये हि प्रकटाः दृश्यन्ते, सत्यमेतत्, परन्तु शोकः किमर्थं भवति? अर्जुन, यत् ज्ञानं वास्तविकरूपेण ज्ञातव्यं भवति, तस्य अभावात् हि शोकादिविकाराः मनसि उत्पद्यन्ते। तत् किं, कथं च ज्ञातव्यं भगवन्? अस्य शरीरिणः कथनं, दर्शनं, श्रवणं च आश्चर्यवत् भवति। अर्थात् एतादृशं ज्ञानम् इन्द्रियैः, मनसा, बुद्ध्या, विवेकेन च न ज्ञायते, न सम्भवेद्वा। अतः एव शरीरसन्दर्भस्य तथ्यमेतत् श्रुत्वा कश्चित् ज्ञातुं न शक्नोति, अर्थात् स्वस्य अनुभवः स्वयमेव भवति। तथापि सः अनुभवः कीदृशः स्यात् भगवन्? हे भारत, प्रत्येकं प्राणिनां शरीरेषु स्थितः अयम् आत्मा नित्यम् अवध्यः एव, अर्थात् अस्मिन् हननक्रिया न प्रभवति। एवं प्रकारेण सम्यक् अभिज्ञाय त्वं कञ्चन प्राणिनं शोचितुं नार्हसि। मत्तः शोकनिवारणाय त्वया बहुधा उक्तं चेदपि अहं पापाद् अत्यन्तं बिभेमि। तस्य निवारणं कथं स्यात्? अस्मिन् विषये कृपया कथय भगवन्। अर्जुन, त्वम् आदौ स्वधर्मं पश्य, तद्दृष्ट्वा त्वं बिभेतुं नार्हसि। यतोहि धर्ममयात् युद्धात् श्रेयस्करं कार्यं क्षत्रियस्य कृते अन्यत् न किमपि स्यात्। तर्हि कश्चन क्षत्रियः सदैव अनवरतं च युद्धं हि कुर्यात् किम्? न हि भ्राता, स्वतः एव पुरतः उपस्थितं युद्धं तु क्षत्रियस्य कृते अपावृत्तं स्वर्गद्वारं भवति। अतः पार्थ,
ईदृशं युद्धं ये क्षत्रियाः लभन्ते ते तु भाग्यशालिनः एव। यदि पुरतः एवं स्वतः समागतं युद्धम् अहं न कुर्यां तदा किं भवेत्? पार्थ, यदि त्वम् एतादृशं धर्ममयं स्वतः प्राप्तं च युद्धं न करिष्यसि तदा तव क्षात्रधर्मः विनश्यति, तव कीर्तिनाशः भविष्यति, तथैव धर्मेण विच्युतः त्वं पापमवाप्स्यसि। भगवन्, अनेन मम कीर्तिनाशः हि भवेत्, नाम तेन किं मम? न हि पार्थ, त्वं यदि क्षत्रियः भूत्वा अपि एतद् युद्धं न करिष्यसि तदा देवः, मनुष्यः, किन्नरः इत्यादयः सर्वे तव एनाम् अपकीर्तिं बहुकालपर्यन्तं परस्परं कथयिष्यन्ति। सम्मानीयस्य पुरुषस्य सा अपकीर्तिः मरणादपि अतीव दुःखदायिनी भवति इति ज्ञायताम्। अन्यत् किं ज्ञातव्यं मया भगवन्? येषां भीष्मद्रोणादीनां महावीराणां दृष्टौ त्वं बहुमान्यः असि तेषां दृष्टौ हि त्वं लघुतां तुच्छतां वा गमिष्यसि। ते महारथिनः त्वां भयवशतः रणात् उपरतं वंस्यन्ते। एतावदपि अहं सोढुं न शक्नुयां किम्? न हि वीरपुरुषस्य लक्षणं नैव एतत्। त्वम् अपमानं सोढुं नैव शक्स्यसि, यतो हि ते शत्रवः तव वैरभावं साधयितुम् अवसरं प्राप्नुयुः। ते तव सामर्थ्यं निन्दन्तः बहून् अवाच्यवादान् कथयिष्यन्ति। इतोपि लज्जाजनकं दुःखतरं च अन्यत् किं स्यात्? यद्यहं युद्धं न कुर्यां तर्हि ते मां भयातुरं मत्वा निन्देयुः। निन्दन्तु नाम तेन मम किम्? पुनश्च यदि युद्धं कुर्यां चेत् किं स्यात् भगवन्? अर्जुन, हठं त्यज। क्षत्रियस्य कृते एतन्न शोभते। यदि त्वं युद्धे हतः तदा स्वर्गं प्राप्स्यसि, यदि विजयी स्याः तर्हि पृथिव्याः राज्यभोगं प्राप्स्यसि। एवम् उभयथा तव लाभः दृश्यते। अतः कृतनिश्चयः त्वं युद्धाय उत्तिष्ठ। युद्धं नाम हननं, हिंसा व एव नु? किम् अनेन दुष्कार्येण अहं पापं न प्राप्स्यामि भगवन्? न हि भ्रातः, पापं तु स्वार्थबुद्धिकारणतः भवति। अतः त्वं जयाजयौ लाभालाभौ सुखदुःखे च समीकृत्वा अर्थात् एषु समबुद्धिं विधाय युद्धम् आचर। अनेन विधेन युद्धेन त्वं पापं न अवाप्स्यसि।